समर्पयामि ओम अस्मद्गुरुभ्यो नमः पाद्यं समर्पयामि ओम अस्मद्गुरुभ्यो नमः आचमनीयं समर्पयामि ओम अस्मद्गुरुभ्यो नमः पंचामृतस्नानं समर्पयामि ओम आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवाभागस्य संगते ओम दधिक्रान्नाकारिशं विष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्रणआयुगुं शिवारिषते ओम मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुदोषसि मधुमक्तार्थिवहुं रजः मधुद्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः ओम चरणं पवित्रं विदतं पुराणं येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूतादि पाप्मानमराति तुदरेम ओम अस्मद्गुरुभ्यो नमः अंता చెప్పాలి ओम अस्मद्गुरुभ्यो नमः लोतवस्त्रं समर्पयामि ओम अस्मद्गुरुभ्यो नमः वस्त्रयुग्मं समर्पयामि ओम अस्मद्गुरुभ्यो नमः दिव्यश्रीचन्दनं समर्पयामि ओम अस्मद्गुरुभ्यो नमः पुष्पैः पूजयामि अष्टोत्तर शतनामार्चन